नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्रम्। एतस्य संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रम वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। प्रमाणपत्र पाठ्यक्रमस्य पाठ्यपुस्तकं वाक्यविस्तरः। एतस्य अद्य वयं दशमं पाठं पठामः। गतदिवसे वयम् अभ्यासं कृतवन्तः अस् धातुः अस् क्रियापदम्। अद्य किञ्चित् पुनः स्मरणं कारयामि। अत्र दशमे पाठे अपि तस्य प्रयोगः अस्ति। अस् क्रियापदम् अस्ति स्तः। एतस्य वर्तमानकालस्य प्रारूपं कः वदति? अस् धातु वर्तमानकालस्य प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः पूर्णं प्रारूपं कः वदति? अहं वदामि। आम्, स्वागतम्। कः वदति? अहं वदामि। आमां, वदतु जागृति महोदय। अस धातु वर्तमानकाले प्रथम पुरुष अस्ति स्तः सन्ति, मध्यम पुरुष असि स्थः स्थ, उत्तम पुरुष अस्मि स्वः स्मः। सुन्दरं, बहु उत्तमम्। मध्ये एकं शब्दं स्थापयित्वा वाक्यपूर्तिः। पुल्लिङ्गे शिक्षकः, बालकः, युवकः, लेखकः। अहं, स, त्वं, सः। सः शब्द प्रथमपुरुषे कः वदति? अस्ति स्तः सन्ति। सः युवकः अस्ति। शिक्षकः अस्ति, शिक्षकौ स्तः, शिक्षकाः सन्ति। प्रथमपुरुषस्य शब्दं स्थापयित्वा सः शिक्षकः अस्ति एवं। पुनः एकवारम्। अच्छा, एषः शिक्षकः अस्ति, एतौ शिक्षकौ स्तः, एते शिक्षकाः सन्ति। सुन्दरं। मध्यमपुरुषे त्वं शिक्षकः असि, युवां शिक्षकौ स्तः, यूयं शिक्षकाः स्तः। समीचीनम्। अहं छात्रा अस्मि, वयं छात्रौ स्वः, द्विवचने आवां छात्रौ स्वः, वयं छात्राः स्मः। समीचीनं, सुन्दरम्। अस्ति स्तः सन्ति, असि स्थः स्थ, अस्मि स्वः स्मः। पुल्लिङ्गे उक्तवती, एवमेव स्त्रीलिङ्गे पुत्री, जननी, बालिका, छात्रा, शिक्षिका। एकं स्त्रीलिङ्गशब्दम् ईकारान्त स्त्रीलिङ्गशब्दं योजयित्वा अस्ति क्रियापदस्य 9 रूपाणि कः वदति स्त्रीलिङ्गे? अन्यः कोऽपि कः वदति? नास्ति कोऽपि? अहं वदामि वा? आम्, वदतु। वदतु। प्रथमपुरुषे सा नदी अस्ति, ते नद्यौ स्तः, ताः नद्यः सन्ति। सुन्दरम्। मध्यमपुरुषे त्वम् अध्यापिका असि, युवाम् अध्यापिके स्तः, यूयम् अध्यापिकाः स्तः। समीचीनम्। अहं गृहिणी अस्मि, आवां गृहिण्यो स्वः, वयं गृहिण्यः स्मः। समीचीनं, सुन्दरं, बहु उत्तमम्। अस्तु, अस्ति स्तः सन्ति एतस्य क्रियापदस्य प्रयोगः कथं भवति, कुत्र भवति, कदा भवति इति सर्वेषां स्पष्टं खलु?
कुत्रापि कष्टं खलु? न आचार्य। न आचार्य। कष्ट समीचीनं। तर्हि अविलम्बम् एकं पाठं पठामः। मम नाम राजेशः। अहं संस्कृतशिक्षकः। मम नाम राजेशः अस्ति। मम नाम अस्ति। मम नाम राजेशः अस्ति। अहं शिक्षकः अस्मि। अहं शिक्षकः अस्मि। अहं संस्कृतं पाठयामि। अहं गोवा प्रदेशे निवासं करोमि। गोवा प्रदेशे निवसामि। मम देशस्य नाम भारतम् अस्ति। मम देशस्य नाम भारतम् अस्ति। अतः अहं भारतीयः अस्मि। अहं गोवा प्रदेशे निवसामि। मम देशस्य नाम भारतम् अस्ति। अहं भारतीयः अस्मि। मीना रावल, मीना महोदया, भवती कुत्र निवसति? अहं सूरत नगरे निवसामि। निवसामि। भवत्याः देशस्य नाम किम्? मम देशस्य नाम भारतः। भारतं, सुन्दर। भवत्याः देशस्य नाम भारतं। भवती भारतीया अस्ति। भवती भारतीया अस्ति। समीचीनम्। अमित महोदय, भवान् भारतीयः अस्ति वा? भास्कर महोदय। आम् आचार्य। सुन्दर। भवतः देशस्य नाम किं? भास्कर महोदय। नमो नमः। नमो नमः, स्वागतम्। आं महोदय, अहं भारतीय अस्मि। सुन्दरं। मम देशस्य नाम भारतम् अस्ति। अहं भारतीयः अस्मि। अहं भारतीयः अस्मि। भवान् भारतीयः अस्ति। भवती भारतीया अस्ति। वयं भारतीयाः स्मः। अहं भारतीयः अस्मि। आवां भारतीयौ स्वः। वयं भारतीयाः स्मः। अस्तु, एकं पाठं पठामः। अत्र किम् अस्ति? वयं भारतीयाः स्मः। अहं फलकं दर्शयामि। पाठं पठामः। भारती जाधव, भारती महोदय, भवती पठति वा पाठं? आम्। अस्तु, पठतु। पृष्ठसङ्ख्याम् उपरि पश्यतु। 23, तर्हि 23, पृष्ठसङ्ख्या 23। पृष्ठसङ्ख्या 23। दशमः पाठः। पाठस्य नाम वयं भारतीयाः। पाठ्यबिन्दु असधातुः। वर्तमानकाले 3 पुरुषेषु एषः भारतदेशः अस्ति। एषः प्राचीन ऐतिहासिकः सांस्कृतिकदेशः अस्ति। अत्र अनेकाः भाषाः, विविधानि मतानि च सन्ति। बहुविधाः आचाराः, विचाराः च सन्ति। तथापि वयं भारतीयाः संस्कृतसूत्रबद्धाः स्मः। वयं भारतीयाः इति भावना अत्र सुदृढा अस्ति। भवान् हिन्दुः अस्ति। सः मुस्लिमः अस्ति। त्वं क्रैस्तः असि। अहं सिक्खः अस्मि इति एषा भावना अत्र वैदिका न अस्ति। वयं
सर्वे भारतीयाः स्मः भारतीयाः वयं धन्याः। सुंदरम, बहु उत्तमम्। पृष्ठ संख्या 23 दशमः पाठः। कतमः पाठः? दशमः पाठः। दशमः पाठः। पाठस्य नाम वयं भारतीयाः। पाठस्य नाम किं? वयं वयं भारतीयाः। सुंदरम। पाठ्यबिन्दुः अस्थातुः वर्तमानकाले त्रिषु पुरुषेषु। एषः भारतदेशः अस्ति। एषः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति। अत्र अनेकाः भाषाः सन्ति। अत्र अनेकाः भाषाः विविधानि मतानि च सन्ति। बहुविधाः विचाराः, बहुविधाः आचाराः, विचाराः च सन्ति। तथापि वयं भारतीयाः संस्कृतसूत्रबद्धाः स्मः। विचाराः बहुविधाः सन्ति, आचाराः बहुविधाः सन्ति, तथापि वयं संस्कृतसूत्रबद्धाः स्मः। वयं भारतीयाः इति भावना अत्र सुदृढ़ा अस्ति। भवान् हिन्दुः अस्ति, भवान् हिन्दुः अस्ति, सः मुस्लिमः अस्ति, त्वं क्रैस्तः असि, त्वं क्रैस्तः असि, अहं सिक्खः अस्मि इति एषा भावना अत्र बाधिका नास्ति, न अस्ति। वयं सर्वे भारतीयाः स्मः। अहं सिक्खः अस्मि, अहं भारतीयः अस्मि, त्वं क्रैस्तः असि, त्वं भारतीयः असि, सः मुस्लिमः अस्ति, सः भारतीयः अस्ति, भवान् हिन्दुः अस्ति, भवान् भारतीयः अस्ति। वयं हिन्दु, मुस्लिम, सिख, क्रैस्त सर्वे अपि वयं भारतीयाः स्मः। वयं भारतीयाः धन्याः स्मः। भारतीयाः वयं धन्याः। एषः भारतदेशः अस्ति। एकं वाक्यमस्ति, अत्र क्रियापदम् अस्ति वा? आमाचार्य। नास्ति क्रियापदम्? आमाचार्य। किं क्रियापदमस्ति? अस्ति। अस्ति। हाँ, ध्यानपूर्वकं शृण्वन्तु। अस्ति। मम प्रश्नः अस्ति, ध्यानपूर्वकं शृण्वन्तु। उत्तरं वदन्ति भवन्तः, अनन्तरं माइक तत्कालं म्यूट् कुर्वन्तु। पुनः उत्तरं प्रश्नं पृच्छामि, पुनः अनम्यूट् कृत्वा वदन्तु, पुनः म्यूट् कुर्वन्तु। हाँ, अस्ति। कः अस्ति? भारतदेशः अस्ति। सुन्दरं। भारतदेशः अस्ति। कः भारतदेशः अस्ति? एषः भारतदेशः ऐतिहासिक सांस्कृतिक देशः अस्ति। न न न न न, अत्रैव पश्यतु, वाक्यम् एकम्। अहं द्वितीयवाक्यं न उक्तवान्, अग्रे न गच्छन्तु। एषः भारतदेशः अस्ति। कः भारतदेशः अस्ति? एषः भारतदेशः अस्ति। हाँ, सुन्दरं। प्रश्नः प्रथमवाक्यस्य अस्ति, तर्हि उत्तरमपि अत्र पर्यन्तं। पुनः एकम् एकं शब्दम् अग्रे गच्छामः, पूर्णं वाक्यं न। समीचीनं। द्वितीयं वाक्यम्। एषः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति। अत्र क्रियापदं किं? क्रियापदम् अस्ति। अस्ति।
सांस्कृतिकदेशः अस्ति। कीदृशः देशः अस्ति? सांस्कृतिक सांस्कृतिक देशः अस्ति। अस्ति एषः अस्ति, क्षम्यताम्, अस्ति एषः अस्ति। कः अस्ति? एषः अस्ति शृण्वन्तु, प्रथमं शृण्वन्तु। अस्ति क्रियापदम् अस्ति। किं क्रियापदम्? अस्ति अस्ति। एषः अस्ति। कः अस्ति? एषः अस्ति न न न एक्स्प्रेस् मास्तु कोकिला महोदय, शृणोतु प्रथमम्। एषः अस्ति। कः अस्ति? एषः अस्ति सांस्कृतिकदेशः अस्ति। अहं प्रथमम् एव उत्तरं वदामि, अनन्तरं प्रश्नं पृच्छामि। एषः अस्ति, ये आपका उत्तर है। वैष्णवी महोदय माइक सम्यक् करोतु, तत्र कोलाहलः बहु भवति। एषः अस्ति। कः अस्ति? एषः अस्ति एषः अस्ति। सुन्दरम्। एषः अस्ति। एषः सांस्कृतिकदेशः अस्ति। एषः कीदृशः देशः अस्ति? एषः एषः सांस्कृतिक देशः अस्ति। एषः सांस्कृतिकदेशः अस्ति। एषः कः देशः अस्ति? एषः सांस्कृतिकदेशः अस्ति सुन्दरम्। एषः कीदृशः सांस्कृतिकदेशः अस्ति? एषः प्राचीनः सांस्कृतिकदेशः अस्ति। एषः कीदृशः सांस्कृतिकदेशः अस्ति? एषः प्राचीनः सांस्कृतिकदेशः अस्ति। एषः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति। एषः प्राचीनः कीदृशः सांस्कृतिकदेशः अस्ति? एषः प्राचीनः हाँ, प्रत्येकं शब्दं स्वीकुर्मः, तर्हि प्रश्नं कृत्वा स्वीकुर्मः। एकः प्रश्नः एकं शब्दं स्वीकुर्मः, द्वितीयः प्रश्नः द्वितीयं शब्दं स्वीकुर्मः, तृतीयः शब्दः तृतीयं शब्दम्। एकवारम् एव सर्वाणि पदानि अथवा सर्वान् शब्दान् न स्वीकुर्मः। सम्यक्? अत्र अनेकाः भाषाः सन्ति। अत्र अनेकाः भाषाः सन्ति। क्रियापदं किम्? सन्ति। सन्ति। काः सन्ति? अनेकाः भाषाः एकः शब्दः, एक एक्स्प्रेस् मास्तु लोकल गाड़ी। अनेकाः भाषाः सन्ति। शब्दद्वयं मास्तु, एकमेव शब्दम्। अनेकाः सन्ति। न, अनेकाः सन्ति इति वाक्यं न भवति। अनेकाः भाषाः सन्ति। न, हाँ, भाषाः सन्ति। भाषाः सन्ति। पुनः एकवारं अभ्यासं कारयामि। क्रियापदं किम्? सन्ति। भाषाः सन्ति। काः सन्ति? भाषाः सन्ति। कति भाषाः सन्ति? अनेकाः भाषाः सन्ति। अनेकाः भाषाः सन्ति। कुत्र अनेकाः भाषाः सन्ति? अनेकाः भाषाः सन्ति। अत्र अनेकाः भाषाः सन्ति। एकं वाक्यं सम्पन्नम्। अत्र विविधानि मतानि सन्ति। अत्र विविधानि मतानि सन्ति। क्रियापदम् सन्ति। सन्ति। मतानि सन्ति। कानि सन्ति? मतानि सन्ति। मतानि सन्ति। कानि मतानि सन्ति?
विविधानि सन्ति। विविधानि मतानि सन्ति। कुत्र विविधानि मतानि सन्ति? अत्र विविधानि मतानि सन्ति। अत्र विविधानि मतानि सन्ति। अत्र इत्युक्ते भारतदेशे। अत्र इत्युक्ते भारतदेशे। भारतदेशे अनेकाः भाषाः सन्ति। विविधानि मतानि च सन्ति। मतानि हिन्दुमतं, क्रैस्तमतं, मुस्लिममतम् इत्यादीनि मतानि। प्रश्नाः सन्ति, अहम् अनन्तरं कारयामि। अधुना एकवारं पाठम् अग्रे सारयामि। प्रश्नं लिखित्वा स्थापयन्तु, अवसरं ददामि। बहुविधाः आचाराः विचाराः च सन्ति। बहुविधाः आचाराः विचाराः च सन्ति। क्रियापदं किम्? सन्ति। बहुवचन। सन्ति। विचाराः सन्ति। के सन्ति? सन्ति। हाँ। के सन्ति? आचाराः विचाराः च सन्ति। के सन्ति? आचाराः विचाराः च सन्ति। कति विधाः आचाराः विचाराः च सन्ति? बहुविधाः बहुविधाः। विध शब्द। किसी का माइक बहुत ज्यादा डिस्टर्ब कर रहा है पीछे से। एक बार अपना माइक चेक कीजिए, आपका माइक हिल रहा है या तो स्पीकर पे है। यदि स्पीकर पे है तो आप ना बोलिए, स्पीकर आपका बंद कीजिए। ईयरफोन है तो ही आप उत्तर दीजिए, नहीं तो म्यूट रख सकते हैं। हाँ, बहुविधाः। विध शब्द प्रकार अर्थे। बहुप्रकाराः, बहुप्रकारस्य। आचाराः सन्ति। आचार इत्युक्ते आचरणम्। अनेक प्रकार की सभ्यताएं, आचार और विचार। अत्र बहुविधाः आचाराः विचाराः च सन्ति। कुत्र बहुविधाः आचाराः विचाराः च सन्ति? अत्र बहुविधाः आचाराः च सन्ति। भारतदेशे आचाराः विचाराः च सन्ति। अत्र बहुविधाः आचाराः विचाराः च सन्ति। अत्र इत्युक्ते भारतदेशे अनेक प्रकारस्य आचाराः आचरणानि सन्ति। गुजरातं गच्छामः, भिन्नः आचारविचारः। मुम्बै महाराष्ट्रं गच्छामः, भिन्नः आचारविचारः। दक्षिणभारतं गच्छामः, भिन्नः आचारविचारः। गोवाप्रदेशम् आगच्छामः, अत्र आचाराः विचाराः भिन्नाः। उत्तरभारते, पूर्वभारते, पश्चिमभारते सर्वत्र आचाराः भिन्नाः सन्ति। विचाराः अपि कदाचित् भिन्नाः सन्ति। तथापि इत्युक्ते पुनरपि, फिर भी वयं भारतीयाः। आचाराः भिन्नाः सन्ति, विचाराः अपि भिन्नाः सन्ति, तथापि वयं भारतीयाः संस्कृतसूत्रबद्धाः स्मः। एकं सूत्रमस्ति, माला भवति। मालां जानन्ति भवन्तः? आचार्य। मालायां बहूनि पुष्पाणि भवन्ति। पाटलपुष्पं, कमलपुष्पं, बहुविधानि पुष्पाणि भवन्ति। विविध रङ्गस्य, विविध सुगन्धस्य, विविध आकृतिः, विभिन्नानि पुष्पाणि भवन्ति। पुनरपि एकं सूत्रं भवति। एकं सूत्रं। सूत्रम् इत्युक्ते किम्? धागा। यत्र सर्वाणि पुष्पाणि समानरूपेण ग्रथितानि भवन्ति, गूथे हुए होते हैं, एक धागे के अंदर गूथे हुए। एवमेव वयं सर्वे भारतीयाः संस्कृतसूत्रबद्धाः स्मः। अत्रापि एकं सूत्रम् अस्ति, सर्वेषाम् एकता सूत्रम् अस्ति, संस्कृतं, संस्कृतभाषा। संस्कृतभाषायाः सूत्रम् उत्तरभारते अस्ति, दक्षिणभारते अस्ति, पूर्वपश्चिममध्यभारते अपि अस्ति। सर्वत्र एषा भाषा समानरूपेण अस्ति। वयं भारतीयाः इति भावना। विचाराः भिन्नाः, किन्तु वयं भारतीयाः इति भावना अत्र सुदृढा अस्ति। क्रियापदम् अस्ति।
अस्ति भावना अस्ति का अस्ति भावना भावना अस्ति भावना अस्ति भावना सुदृढ़ा अस्ति भावना कीदृशी अस्ति भावना दृढा दृढा अस्ति हाँ वयं भारतीया इति भावना सुदृढ़ा अस्ति का भावना सुदृढ़ा अस्ति वयं भारतीयाः दृढा अस्ति वयं भारतीयाः इति भावना अत्र सुदृढ़ा अस्ति सुदृढ़ मजबूत भवान् अस्ति कः भवान् हिन्दुः अस्ति क्रियापदम् अस्ति किं क्रियापदम् अस्ति कः अस्ति हिन्दुः अस्ति हिन्दुः अस्ति कः हिन्दुः अस्ति भवान् अस्ति भवान् हिन्दुः अस्ति सः मुस्लिमः अस्ति क्रियापदं किम् अस्ति कः अस्ति सः मुस्लिमः अस्ति मुस्लिमः अस्ति सः मुस्लिमः अस्ति सः मुस्लिमः अस्ति सः मुस्लिमः अस्ति त्वं क्रैस्तः असि क्रियापदं किम् असि कः असि क्रैस्तः अस्ति क्रैस्तः असि कः क्रैस्तः असि त्वं क्रैस्तः अस्ति अहं सिक्खः अस्मि सर्वेषां मैक् बहु डिस्टर्ब् करोति ध्वनिश्रवणे कष्टं भवति शाहाजी किम् अस्ति नाम आप में से किसी का माइक बहुत डिस्टर्ब कर रहा है पश्चिंतु अपना अपना माइक एक बार देखिए आप बोलते हैं चलेगा यदि आपको वहां से माइक की या कुछ टेक्निकल फॉल्ट है तो आप म्यूट करके बोलिए ताकि आपकी आवाज बोलने का अभ्यास तो हो लेकिन आवाज से किसी को डिस्टर्ब ना हो हाँ अहम सिक्खः अस्मि किम क्रियापदम अस्मि सुंदरम कः अस्मि सिक्खः अस्मि वैष्णवी महोदय आपका भी माइक जो है संभालिए थोड़ा सा देखिए वहां पर हाँ कः सिक्खः अस्मि अहम सिक्खः अस्मि हाँ जिनके माइक से यहाँ तक आवाज डिस्टर्ब होके आ रही वो म्यूट करके अपने ही स्थान पर बोलिए अभ्यास समान होगा हाँ, अहम सिक्खः अस्मि अहम सिक्खः अस्मि अस्तु अहम सिक्खः अस्मि इति एषा भावना अहम भवान् हिन्दुः अस्ति इति एषा भावना सः मुस्लिमः अस्ति इति एषा भावना त्वं क्रैस्तः असि इति भावना अहम सिक्खः अस्मि इति भावना एषा भावना अत्र भारतदेशे एषा भावना बाधिका न भवति भेदिका न भवति भेदं न करोति भवान् हिन्दुः अस्ति पुनरपि भारतीयः अस्ति एषः मुस्लिमः अस्ति पुनरपि भारतीयः अस्ति भेदः नास्ति सः सिक्खः अस्ति भेदः नास्ति अहं क्रैस्तः अस्मि अतः उच्चः अस्मि त्वं हिन्दुः अस्ति अतः भिन्नः अस्ति इति भेदः नास्ति अत्र कुत्रापि भेदः नास्ति सर्वे अपि समाना सबका साथ सबका विकास सर्वेषां समानरूपेण कानून पक्षतः संविधान पक्षतः समानः अधिकारः अस्ति यदि भारतीयः अस्ति तर्हि सः हिन्दुः भवतु मुस्लिमः भवतु सिक्खः भवतु क्रैस्तः भवतु अथवा पारसी जैन बौद्ध अन्यमत सर्वे अपि समानाः सन्ति कुत्रापि भेदभावः संविधान पक्षतः नास्ति वयं मनुष्याः कदाचित् अज्ञानकारणेन भिन्नं कुर्मः चलति किन्तु देशपक्षतः भेदभावः नास्ति वयं सर्वे भारतीयाः स्मः किमर्थं भेदः नास्ति वयं सर्वे
भारतीयाः स्मः। क्रियापदं किम्? स्मः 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 हाँ, परीक्षा है आपकी, ध्यान से उत्तर बोलना। स्मः, के स्मः? भारतीयाः स्मः वयं स्मः। वयं के वयं स्मः वयं के स्मः? वयं सर्वे वयं भारतीयाः भारतीयाः सर्वे भारतीयाः स्मः। वयं भारतीयाः स्मः। वयं भारतीयाः स्मः। केवलं स्मः इति स्थापयामः, भारतीयाः स्मः इत्यपि चलति, किन्तु उचितमस्ति वयं स्मः। वयं के स्मः? वयं भारतीयाः स्मः। वयं के भारतीयाः स्मः अथवा वयं कति भारतीयाः स्मः? वयं सर्वे भारतीयाः स्मः भारतीयाः स्मः। वयं सर्वे भारतीयाः स्मः। भारतीयाः वयं धन्याः। अत्र क्रियापदम् अस्ति वा? धन्याः नास्ति नास्ति क्रियापदं नास्ति वयं क्रियापद नहीं नास्ति क्रियापदं नास्ति। अस्तु, क्रियापदम् आवश्यकम् अस्ति वा? क्रियापदम् आवश्यकम् अस्ति वा? क्रियापदं यदि योजयामि, क्रियापदं स्थापयामि, तर्हि किं क्रियापदम् आगच्छति? स्मः सन्ति स्मः सन्ति स्मः सन्ति स्मः स्मः अथवा सन्ति? स्मः किमर्थं स्मः? वयं वयं भारतीयाः वयं धन्याः स्मः सन्ति उत्तम पुरुष क्या है बात है। बहुवचन संति वाले कौन हैं? एक बार चेहरा देखेंगे। वयम वयम स्मः। वयम अच्छा है स्मः। गुरुजी, आपको दिख नहीं रहा है कौन गलत बोल रहा है। हाँ, सुनाई दे रहा है। नम नास्ति। भारतीयाः धन्याः स्मः। इस पाठ में हमें यही सीखना है, कुत्र अस्ति, कुत्र सन्ति, कुत्र स्मः, कुत्र असि, कुत्र स्थः। एतस्य विवेकपूर्वक प्रयोग। अहम पाठम पाठितवान। आप में से कुछ लोग हस्त उत्तोलनम कुर्वन्ति, हाथ उठा रहे थे। अधुना प्रष्टुम शक्नुवन्ति, पूछ सकते हैं। कुछ आपके क्या प्रश्न थे? मैंने जानबूझ के डिस्टर्ब ना हो इसके लिए सबको अवॉइड किया था। मयूरी महोदया, लता महोदया। हाँ, पृच्छतु लता महोदया, किं पृच्छति? हाँ गुरुजी, आपने ए दो तीन बोला कि ए दृश्य के दृश्य के दृश्य। हाँ ठीक है, वो शब्द क्या है और कब प्रयोग होता है? अस्तु, राधा महोदया, मयूरी महोदया। गलती से हुआ था आचार्य जी। गलती? इतनी बड़ी गलती? अस्तु, चिंता न, क्षमा कर दी, चलिए गलती। मयूरी महोदया। ये मुझे कुछ वर्ड्स के मीनिंग्स पूछने थे। मतानी मतलब? हाँ ओके, पूछ लीजिए, शब्द में अर्थ बता दे रहा हूँ। मतानी और इतोपि? बहुविद्याः। अस्तु, इतोपि? सूत्रबद्धाः। इतोपि? सुदृढ़। ठीक, ठीक है, मैं वही आने वाला था। इसी का समाधान अगला अभ्यास है। ठीक है, अस्तु। और किसी ने हाथ खड़ा किया था? मैंने एंड्राइज को लोअर किया था। अस्ति वा? ठीक है, ये पाठ हमने पढ़ा। पाठ को हमारे पढ़ने का ये एक क्रम है। सर्वप्रथम हम पहले पाठ हम पढ़ते हैं, फिर इस तरह से प्रश्नोत्तर करते हैं। इसको आकांक्षा प्रश्न, आकांक्षा शैली अथवा आकांक्षा प्रश्न कहते हैं। इस प्रश्न शैली को क्या कहते हैं? आकांक्षा आकांक्षा प्रश्न शैली। एषा आकांक्षा प्रश्न शैली अस्ति। अत्र प्रथमं वयं वाक्यस्य क्रियापदं स्वीकुर्मः। किं स्वीकुर्मः? क्रियापदं। अनन्तरं पदस्य परिचयं कुर्मः। तर्हि पदः, तत्र प्रथमं कर्तृपदं, विशेषणपदं, विशेष्यपदम् एवं क्रमेण स्वीकुर्मः। अस्ति, तर्हि अस्ति के साथ संबंध होने वाला उस वाक्य में एक सबसे अधिक संबंध वाला पद होगा। तो तत्पदम किम, कौन सा पद? कः अस्ति, का अस्ति, किम अस्ति। एषः वयम्। उसके बाद आगे एक एक, हाँ, तो एक एक हम
एकम एकम पदम स्वीकुर्मः, एक सह द्वित्राणि पदानि न स्वीकुर्मः। कोई कोई प्रसंग ही ऐसा आता है जहाँ 2-3 पद इकट्ठे लेते, जैसे वयम भारतीयाः इति भावना अत्र भेदिका नास्ति। तब पूछा जाएगा का भावना, तर्हि वयम भारतीयाः इति। एतादृश कहीं पर रेफरेंस हो, संदर्भ हो, उद्धरण, वहां पर ऐसा हो सका है, बाकी अन्यत्र एवं न भवति। तर्हि एकम सर्वप्रथमं क्रियापदम, अनंतरम कर्तापदम, अनंतरम भिन्न भिन्नानि पदानि स्वीकुर्मः। तो ये आकांक्षा प्रश्न शैली कहते हैं। और जब इस तरह से हम पाठ का अभ्यास करते हैं, एतेन अस्माकं बौद्धिक सामर्थ्यम अधिकं वर्धते, उन्नतं भवति, प्रवृद्धं भवति। पुनः एवमेव अभ्यासं कुर्मः, अस्माकं संभाषणस्य अभ्यासः उत्तमः भवति, संभाषणस्य दक्षता आगच्छति। शनैः शनैः वयं संभाषणं प्रति अग्रेसराः भवामः। उच्चारण का अभ्यास होता है, उसमें हम भाषा के साथ पदों का जो संबंध होता है क्रियापद के साथ, वो हम लगाना सीखते हैं। तो ऐसे एक एक पद का अभ्यास होता है। एतेन अस्माकं चिंतनम अपि सक्रियम भवति, बौद्धिक चिंतनम। कि नहीं तो क्या आता, शॉर्टकट किया, अनुवाद किया, ट्रांसलेशन में आप तुरंत समझ जाते शॉर्टकट में, किंतु बौद्धिक सामर्थ्यम अधिकम न भवति। अतः पाठस्य एषा शैली अस्ति, आकांक्षा शैली। भवन्तः अपि पठन्ति, अधुना अहं 2-3 वाक्यानि स्वीकरोमि, 2-3 वाक्य में आकांक्षा करूंगा, धीरे धीरे आपकी तरफ डाइवर्ट करूंगा। आपको वो शैली अपनानी है, प्रश्न करना सीखना है। सीखेंगे ना? अनंतरम वयम अनंतरम अग्रिमं चरणम् अस्ति कठिन शब्दानाम् अर्थः। अत्र कठिनाः शब्दाः सन्ति, अपरिचिताः। कठिनः इति नास्ति, वस्तुतः कठिनः शब्दः नास्ति, अपरिचितः शब्दः अस्ति, नूतनः शब्दः अस्ति, तस्य अर्थज्ञानम्। अस्तु, तर्हि वयम् एतत् चरणं प्रविशामः। अत्र अनेके शब्दाः सन्ति, अपरिचिताः शब्दाः, नूतनाः शब्दाः। एषः भारतदेशः अस्ति, एषः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति, सर्वं परिचितमस्ति। अत्र अनेकाः भाषाः सन्ति, अत्र विविधानि मतानि। मत इत्युक्ते अपना ओपिनियन अथवा मत शब्द से सामान्य अर्थ ओपिनियन, किंतु यहाँ पर अलग अलग मत पंथ इनको लेकर के हैं। भारत देश में अनेक प्रकार के मत पंथ चलते हैं। धर्म एक है, किंतु वर्तमान में मत पंथ बहुत सारे हैं। तो मत पंथा नाम विषय अस्ति, अलग अलग मत पंथ हैं, विचार अलग अलग है, आचार अलग अलग है। संक्रांति होती है, उत्तर भारत में उसका अलग स्वरूप है। पंजाब में संक्रांति को अलग नाम से जानते हैं और अलग आचार है। उत्तर गुजरात में जाएंगे, वहां पर संक्रांति सब मनाते हैं, उसका नाम अलग है, उसके लिए आचरण, कोई पतंग उड़ा करके मनाते हैं, कोई अलग तरीके से। तो ये अलग अलग आचार विचार है। महाराष्ट्र में, गोवा में आएंगे तो अलग है, दक्षिण भारत में जाएंगे, केरला वगैरह में अलग है। उड़ीसा, बंगाल की ओर जाएंगे तो पर्व वही है, दिन वही है, किंतु आचार विचार, आचाराः विचाराः भिन्नाः सन्ति, पृथक पृथक सन्ति, बहुविधः, बहुत प्रकार के हैं। बहुविधः, विध शब्द इत्युक्ते प्रकार, विविध विविध प्रकार, बहुविध बहुत प्रकार। अधुना स्पष्टं सर्वेषां? आम् आचार्य। वयं भारतीयाः, अत्र विविधाः विचाराः सन्ति। विचार अलग अलग है, तो फिर आपस में सब एक साथ कैसे बैठ सकते हैं? तस्य उत्तरमस्ति तथापि वयं भारतीयाः संस्कृत सूत्रबद्धाः स्म। हम सब संस्कृत सूत्र से बंधे हुए हैं। जैसे एक माला में बहुत सारे फूल होते हैं, वो फूल अलग अलग हो, फिर भी एक माला है तो एक ही तरह से वो बंधे हुए होते हैं। फूल एक दूसरे के साथ घुल मिल जाते हैं ना। सुगंध अलग हो सकती है, रंग रूप अलग हो सकता है, उनकी उत्पत्ति स्थान सब अलग अलग हो सकते हैं, तो फिर भी वो सारे के सारे फूल क्या होते हैं? एक ही माला के हैं, उनमें भेदभाव नहीं होता। वैसे ही हमारे मत, पंथ, आचार, विचार, ये सब कुछ अलग हो सकते हैं, किंतु हम आपस में अलग नहीं है, एक संस्कृत सूत्र में बंधे हुए हैं। आप उत्तर भारत की भाषा लीजिए, संस्कृत का वहां प्रभाव है, वहां पर उनका संस्कृत का
संस्कृत के संस्कार वहां पर मिलेंगे। दक्षिण भारत की भाषाएं लीजिए, उसमें भी संस्कृत के सूत्र आपको मिलेंगे, संस्कृत के भाव वहां मिलेंगे। भारत ले लीजिए, बंगाल, उड़ीसा ले लीजिए, प्रत्येक भाषा में आज भी उड़ीसा की भाषा है, वहां के क्रियापद करंतु, खादंतु ऐसे शब्द वहां भी आते हैं, उड़िया भाषा में भी। दक्षिण भारत की भाषाओं में भी बहुत सारे शब्द ऐसे हैं जो कि संस्कृत के, नीरम, पानी के लिए नीरम शब्द है। यहाँ गोवा की कोंकणी भाषा, यहाँ पर उदक शब्द बोलते हैं पानी के लिए, उदक, उदकम संस्कृत शब्द। हिंदी में जल बोलते हैं, जलम संस्कृत शब्द। तो प्रत्येक भाषा में संस्कृत का समान रूप से प्रभाव है। अंग्रेजी में भी मानते हैं तो है, मातृ शब्द से मातः, मदर, पितृ शब्द से पितः, पातर, फादर, बंधु शब्द से ब्रदर अथवा भ्रातः, भ्रातः शब्द से ब्रदर, स्वसा शब्द से सिस्टर। तो बहुत सारे शब्द ऐसे जो बने हुए। तो सबकी पोषक भाषा है संस्कृत, सबको सहयोग करने वाली भाषा है, किसी को तोड़ने वाली भाषा नहीं है, जोड़ने वाली भाषा है। तो यहाँ क्या कहा है, वयम भारतीयाः संस्कृत सूत्रबद्धाः स्मः, संस्कृत के सूत्र में बंधे हुए हैं। अस्तु, अग्रे चलामः। वयम भारतीयाः इति भावना, यहाँ पर अहम हिंदू अस्मि और अहम भारतीय अस्मि, इनमें से सबसे मजबूत भावना कौन सी है, तो अहम भारतीय अस्मि, प्रथमम अहम भारतीय, अनंतरम हिंदू। हिंदू है इस भारतीय संस्कृति की रक्षा के लिए। अहम मुस्लिमः अस्ति एतस्याः संस्कृतेः पोषक, हम भारतीय पहले है, मुस्लिम बाद में है। देश को बलिदान करने के लिए मुस्लिमों का भी उतना ही योगदान, हिंदुओं ने भी योगदान दिया। क्राइस्तव, पारसी, सिख, जैन, सबका समान अधिकार। तो ऐसा भावना, कौन सी भावना, वयम भारतीयाः, हम सब भारतीय है, इति ऐसा भावना, ये भावना सुदृढ़ा अस्ति, मजबूत है, सुदृढ़। अहम हिंदुः, अहम मुस्लिमः, सः सिक्खः, एषः क्रिश्चनः, कश्चन जैनः, पारसी, सिख, सब अलग अलग मत पंथों से आते हैं, फिर भी ये जो भाव है वो भेदी का नास्ति, अत्र भेदी का नास्ति, यहाँ पर वो भेद करने वाली नहीं है, भेदभाव पैदा करने वाली नहीं है। किमर्थम, वयम सर्वे भारतीयाः स्मः, हम सब भारतीय है, भारतीयाः वयम धन्याः, और हम सब भारतीय धन्य हैं। स्पष्टः पाठः अधुना? आचार्य। समीचीनम्। अधुना कोऽपि अपरिचितः शब्दः अस्ति तर्हि वक्तुं शक्नुवन्ति? न, सर्वे शब्दाः परिचिताः? अस्तु, तर्हि अभ्यासं पश्यामः। प्रथमः अत्र अभ्यासः अस्ति, एकक्षणः। अभ्यासः दशमः। अत्र क्रियापद कोष्ठकम् अस्ति। गतवर्गे वयम् अभ्यासं कृतवन्तः, अतः पुनरावर्तनं न कारयामि। सूचना उदाहरण अनुगुणम्, अत्र एकम् उदाहरणम् अस्ति। उदाहरणानुगुणं प्रथम मध्यम उत्तम पुरुष रूपाणि, प्रथम पुरुष, मध्यम पुरुष, उत्तम पुरुष रूपाणि लिखन्तु। उदाहरणमस्ति सः धीरः, सः धीरः अस्ति, सः अस्ति। द्वितीयं वाक्यं तौ धीरौ स्तः। तौ धीरौ स्तः। अग्रिमं वाक्यं
धीराः सुंदर। धीरः धीरः इत्युक्ते किम? धैर्यशाली, पैशन जिसके अंदर होता है वो, किसी भी काम को करने में जल्दबाजी नहीं करता, अच्छे से सोच विचार करके करने वाला। हाँ, मध्यम पुरुष। त्वम धीरः असि। त्वं धीरः असि। हाँ, धीरौ अग्रे युवां धीरस्थः। सुंदर। अग्रिमं वाक्यं यूयं धीराः स्थः। स्थः अथवा स्थ? ठीक है। इतोपि यानी और भी, सही। हाँ? सप्तमः अहम धीरः अस्मि। आवाम आगे वयम सुन वयम धीराः स्मः। हाँ, कर्तुं शक्नुवन्ति न? धीर शब्दस्य स्थाने अन्य शब्दमपि स्वीकृत्य वयं वाक्यरचनां कर्तुं शक्नुमः। हाँ, अग्रिमः प्रश्नः अस्ति धीरः इत्युक्ते धैर्यशाली। द्वितीयः प्रश्नः पाठानुसारं, सूचना अस्ति पाठानुसारं रिक्तस्थानानि पूरयन्तु। अब इसका उत्तर करने के लिए आपको पाठ का पढ़ना अनिवार्य है। पाठ अनुसारं स्वेच्छया लेखनं नास्ति, पाठे अस्ति तथा लेखनं। भारतदेशः प्राचीनः रिक्तस्थानम् अस्ति। भारतदेशः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति। अत्र रिक्तस्थानं विविधानि मतानि अनेकाः भाषाः विविधानि मतानि च सन्ति। सुंदर। वयं रिक्तस्थानं, तृतीयं वाक्यं संस्कृतसम्बन्धाः स्मः। संस्कृतसूत्रबद्धाः, बन्धाः नहीं बद्धाः। चतुर्थं वाक्यं तृतीयः प्रश्नः अस्ति योग्य क्रियापद। योग्येन क्रियापदरूपेण रिक्तस्थानं पूरयन्तु। क्रियापदं भवन्तः जानन्ति, अस्ति स्तः सन्ति, किन्तु वाक्य अनुसारं योग्यं क्रियापदरूपं किं? तस्य क्रियापदस्य प्रयोगं कृत्वा रिक्तस्थानं पूरयन्तु। रिक्तस्थानं पूरयन्तु। रिक्तस्थानम् इति का विभक्तिः? कौन सी विभक्ति है रिक्तस्थानं में? द्वितीय विभक्ति। द्वितीया विभक्ति। रिक्तस्थानं पूरयन्तु, रिक्तस्थान को पूर्ण कीजिए। हाँ, योग्येन क्रियापदेन पूरयन्तु। त्वं बालकः त्वं बालकः अस्मि। अस्मि वाला कौन है? एक का अस्मि शब्द नहीं दिया। हाँ, अहम तरुणः अस्मि। वयं भारतीयाः स्मः। अस्तु, सर्वे म्यूट कुर्वन्तु। एकमेकं वाक्यं पृच्छामि। प्रवीणा महोदय अनम्यूट करोतु, चतुर्थं वाक्यं वदतु। अनम्यूट करोतु। हाँ, चतुर्थं वाक्यं वदतु। यूयं देशभक्ताः स्तः। यूयं देशभक्ताः स्तः। अनघा सिकेरकर महोदय पंचमं वाक्यम्। आवां धीरौ स्वः। सुंदरम। बीना पटेल महोदय षष्ठं वाक्यम्। शूरौ स्तः। गीता सोलंकी महोदय सप्तमं वाक्यम्।
चतुराः सन्ति। सुंदर। ते चतुराः सन्ति, ते चतुराः स्तः नहीं आएगा, ते स्तः न आचार्य आएगा हाँ। सर। कैसे आएगा? ते का सन्ति। ते के कारण आएगा, आएगा नहीं हाँ। चतुराः बहुवचनम् अस्ति, पश्यन्तु, अतः द्विवचनं न। ते चतुराः सन्ति, एकः एव विकल्पः, केवलं ते सन्ति, ते स्तः। अस्तु, अष्टमं वाक्यं पूर्णं करोतु मारिया महोदय। तौ समर्थौ स्तः। तौ समर्थौ स्तः, सम्यक्। अस्तु, अग्रे अस्ति चतुर्थः प्रश्नः। अत्र षड् गणाः सन्ति, शब्दानां गणः अस्ति, एकः गणः, अत्र चत्वारः शब्दाः, एकः गणः चत्वारः शब्दाः, हिन्दुः, मुस्लिमः, क्रैस्तः, मनुष्यः, चत्वारः शब्दाः। त्रयः शब्दाः सजातीय समान जाति के हैं, एकः विजातीय, उस गण की दृष्टि से एक शब्द अलग है, त्रयः भिन्नाः। अस्तु, गंगा, यमुना, द्रौपदी, कावेरी, एकः शब्दः विजातीयः। द्रौपदी। अस्तु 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 अस्तु, अधुना न पृच्छामि, म्यूट् कुर्वन्तु। संस्कृतं, देवनागरी, हिंदी, मराठी, अत्र एकः शब्दः विजातीयः अस्ति। आनन्दः, हिमालयः, सह्यः, विन्ध्यः, त्रयः शब्दाः समानाः, एकः भिन्नः। तर्हि भिन्नं शब्दं, विजातीयं पदं रेखाङ्कितं कुर्वन्तु, अंडरलाइन, रेखाङ्कितं अंडरलाइन कुर्वन्तु। अस्तु, हिन्दुः, मुस्लिमः, क्रैस्तः, मनुष्यः, अत्र कः शब्दः? मनुष्यः। किमर्थम्? जाति मनुष्य, बाकी के सब लैंग्वेजेस है, हिंदू, मुस्लिम, बाकी के सब रिलीजन है, हिंदू मुस्लिम रिलीजन है। अस्तु, अत्र अन्ये मताः सन्ति अथवा धर्माः सन्ति, एकः मनुष्यस्यैव हिन्दुः धर्म, मनुष्यस्यैव क्रैस्तः धर्मः, मनुष्यस्यैव मुस्लिम धर्मः। समीचीनं। गंगा, यमुना, द्रौपदी, कावेरी। किमर्थम्? बाकी के सब नदी के नाम संस्कृतेन गंगा, द्रौपदी, कावेरी नद्याः। द्रौपदी इकारांत स्त्रीलिंग, गंगा, यमुना, कावेरी नद्याः सन्ति। गंगा नदी, यमुना नदी, कावेरी नदी, द्रौपदी नदी नास्ति, एकारान्त अस्ति, स्त्रीलिंग शब्द अस्ति, किन्तु नदी नास्ति, अतः न विजातीय। संस्कृतं, देवनागरी, हिंदी, मराठी। देवनागरी भाषा है, देवनागरी भाषा, देवनागरी लिपि है, देवनागरी लिपि अस्ति, अन्याः भाषा। आनन्दः, हिमालयः, सह्यः, विन्ध्यः। आनन्दः। किमर्थम्? हिमालयः, विन्ध्यः, पर्वताः सन्ति, हिमालयः पर्वतः सन्ति, हिमालयः पर्वतः अस्ति, सह्यः पर्वतः अस्ति, पर्वतः अस्ति। एते पर्वताः सन्ति, किन्तु आनन्दः पर्वतः नास्ति, पर्वतनाम नास्ति। अस्तु, शैवः, वैष्णवः, पाशुपतः, ब्राह्मणः। जाति अस्ति, ब्राह्मण। पाशुपत अथवा ब्राह्मणः? ब्राह्मण। पाशुपतः। म्यूट् कुर्वन्तु सर्वे। शस्त्र। न म्यूट् कुर्वन्तु, वदामि अहम्। यः शिवस्य पूजां करोति सः शैवः, यः शिवस्य पूजां करोति सः शैवः, यः विष्णोः पूजां करोति सः वैष्णवः, यः पशुपति अपि शिवस्य नाम, पशुपतेः पूजां करोति सः पाशुपतः।
अतः अनुयायी रूपेण शिवस्य अनुयायी शैवः, पशुपतेः अनुयायी पाशुपतः, विष्णोः अनुयायी वैष्णवः। ब्राह्मणः अत्र भिन्नं पदमस्ति, विजातीयं पदं। पाशुपत इति अस्त्रस्य नाम नास्ति अत्र। अस्तु, द्वैतम् अद्वैतं द्वयं विशिष्टाद्वैतम्, अत्र विजातीयं पदं द्वयम्। द्वैतम् इति संप्रदाय, द्वैत परंपरा, अद्वैत परंपरा, विशिष्टाद्वैत परंपरा। द्वयम् इति भिन्नं, भिन्नः शब्दः वा भिन्नं पदम्। सम्यक्। अत्र एतत् सर्वम् अस्ति तत् सामान्य ज्ञान संबंधी प्रश्नाः सन्ति, जनरल नॉलेज संबंधी। अतः संस्कृतस्य सामान्य ज्ञानं, जनरल नॉलेज अपि आवश्यकम्। द्वैत अद्वैत विशिष्टाद्वैत एतेषां विषये अपि किञ्चित् किञ्चित् ज्ञानम् आवश्यकम्। अस्तु, एषः पाठः अत्र सम्पन्नः भवति। पाठे कुत्रापि कष्टम् अस्ति वा, क्लेशः अस्ति वा? न आचार्य। न आचार्य। समीचीनं। समयः अवशिष्टः अस्ति। अधुना किंचित अहम अभ्यासम पुनरावर्तनम कारयामि। अब तक हमने जो पढ़ा है, अब आपकी परीक्षा का काल है। आचार्य जी हाँ, बोलिए। है ये जो दशमः पाठ है ना, उसमें का पहला प्रश्न, हाँ, वो सह धीरः अस्ति तौ धीरौ स्तः ते धीराः सन्ति ताः धीराः सन्ति बोल सकते हैं? नहीं बोल सकते हैं। क्यों? सह तौ ते। ओके। सह पुल्लिंगे अस्ति, तौ पुल्लिंगे, ताः स्त्रीलिंगे, अतः न भवति। सा धीरा अस्ति, ते धीरे सह, ऐसा यदि प्रश्न तब ताः धीराः सन्ति। अच्छा, सह तौ ते। और स्त्रीलिंग का फिर से बताइए। स्त्रीलिंग का सा ते ताः। ताः। ओके, थैंक यू, धन्यवाद। स्वागतम्। अस्तु, तर्हि अधुना अहम् एकम् एकं नाम वदामि, सः एकम् एकं पाठं पठतु। अधुना वर्गम मध्य कोपि न त्यजतु। वर्ग को आप बीच में ड्रॉप नहीं करना, छोड़ना नहीं। ये महत्वपूर्ण है, आप सबके लिए जरूरी है। तो मैं आप लोगों को ये जो अभ्यास करवा रहा हूँ, इसमें आपकी सबकी उपस्थिति अनिवार्य है। किसी को जाना है तो जाने से 1 मिनट पहले मुझे संदेश कीजिएगा, मैं आपको स्वीकृति देता हूँ तो जाइएगा। क्योंकि अब तक जो आपने पाठ पढ़े हैं, उन सब का एक संक्षिप्त पुनरावर्तन यहाँ पर होने जा रहा है। तो इसके लिए आपकी सबकी उपस्थिति इस वर्ग में अनिवार्य है। जाना हो, कुछ अनिवार्य कार्य हो तो अनुमति रहेगी, लेकिन अनुमति लेकर के जाइएगा, वैसे ही लेफ्ट नहीं कीजिएगा। लेफ्ट हो जाए तो वापस ज्वाइन कीजिएगा। पुस्तकम सर्वेषां समीपे अस्ति? अहम अत्र स्क्रीन शेयर करोमि। न आचार्य। हाँ, भास्कर महोदय समीपे नास्ति। अस्तु, चिंता नास्ति। अहम अत्र स्क्रीन अपि दर्शयामि, स्क्रीन शेयर करोमि। एकक्षणं केवलम्। अहम यस्य नाम स्वीकरोमि सः पाठं पठतु, माइक अनम्यूट कृत्वा, माइक ऑन कृत्वा। अन्य सर्वे माइक म्यूट कुर्वन्तु। और जो यहाँ पढ़ रहे हैं माइक पे, उनके साथ आपको भी ये पाठ पढ़ना है। मौन किसी को भी नहीं बैठना, सबको पढ़ना है। और ये पाठ यदि आप आज आपने अच्छे से पढ़ा तो आपका पूरा अब तक जितने पाठ हमें वाक्य इस तरह के पढ़े हैं, इसका पुनरअभ्यास होगा, पुनरावलोकन होगा। तो इसके लिए आपको सबको एक्टिव रहना है। केवल आधे घंटे की एक्सरसाइज है ये। अस्तु, अहम एकैकं नाम स्वीकरोमि, प्रथमं पुस्तकं दर्शयामि, प्रथमं पाठम् उद्घाटयाम। प्रथमपाठतः अपि पूर्वं विषयानुक्रमणि, अस्तु, विषयानुक्रमणिं पठतु। अनिता शेलाडिया, अनिता महोदया अस्ति अथवा हर्षः अस्ति? कः अस्ति? अनिता अस्ति। हाँ, अनिता महोदया विषयानुक्रमणिं पठतु। विषयानुक्रमणि प्रथमः पाठः
पाठस्य नाम मम गृहं, पाठ्यबिन्दुः एषः एषा एतत्। एवं प्रकारेण तीन पंक्तियां पठतु। पुनः द्वितीयः पाठः अग्रे। एक स्थाने उपविशतु, एक स्थान पे बैठ करके या खड़े होके पठतु। हाँ हाँ। स्वागतम्। पृष्ठ संख्या 1, पाठस्य नाम मम गृहं, पाठ्यक्रमांक 1, पाठ्यबिंदु एषः एषा एतत्। पृष्ठ मम संख्या नाम क्रम पृष्ठ देखिए आपकी। संख्या एक मिनट सुनिएगा। आपके स्क्रीन पे आप देख पा रहे होंगे, पहली जो पंक्ति है प्रथमः पाठः, इतना ही। स्क्रीन देख पा रहे? हाँ जी। हाँ, प्रथमः पाठः। दूसरी पंक्ति में है पाठस्य नाम मम गृहम्, और तीसरी पंक्ति है पाठ्य बिंदु एषः एषा एतत्। इसी क्रम से पढ़ना है। हाँ। प्रथमः पाठ नहीं, पाठस्य नाम पहले पाठ क्रमांक प्रथमः पाठः। प्रथमः पाठ ए नहीं समझ पा रहे? समझ रहे सर, पर बोल नहीं पाती, ऐसा हो रहा है। अस्तु, चिंता नास्ति, अन्यं वदामि। हाँ ना, मैं बोलती हूँ। हाँ अस्तु, करोतु प्रयत्नं। हाँ। प्रथमः पाठ, पाठस्य नाम मम गृहं, पाठस्य बिंदु एषः एषा एतत्। पृष्ठ संख्या 1, पृष्ठ संख्या 1। सम्यक्। मम नाम गोविंदः, एतत् मम गृहं। नहीं, पाठ नहीं पढ़ना अभी, पहले विषयानुक्रमणि पढ़नी है, इसलिए आप वहां जा रहे हैं। अच्छा, इंडेक्स वो जो तो दिया हो हुआ गया ना सर। प्रथम पाठ का तो पढ़ लिया मैंने। अस्तु। कृतिका महोदया, भवती पठति वा? आम् आचार्य। हाँ, अत्र इंडेक्स अस्ति, विषयानुक्रमाणि सम्मुखे, क्रमशः पठतु। अहं वदामि तत्र पर्यन्तं पठतु। 15 पाठ। पाठ्यक्रमः द्वितीयः पाठः, पाठस्य नाम उत्तमः छात्रः, पाठ्यबिन्दुः वर्तमानकाले प्रथम पुरुषः ति तः अन्ति। सुन्दरम्। अग्रे। पाठ्यक्रमः तृतीयः पाठः, पाठस्य नाम पाठ्यक्रमः इति न वदतु। तृतीयः पाठः। तृतीयः पाठः, पाठस्य नाम वयं मिलामः, पाठ्यबिन्दुः अहम् आवां वयं, त्वं युवां यूयम्। सुन्दरम्। चतुर्थः पाठः, पाठस्य नाम सज्जनौ रामसूमौ, पाठ्यबिन्दुः एतौ तौ। सुन्दरम्। पंचमः पाठः, पाठस्य नाम वर्षाकालः, पाठ्यबिन्दुः बहुवचनम्। समीचीनम्। षष्ठः पाठः, पाठस्य नाम मथुरा यात्रा, पाठ्यबिन्दुः भवान् भवन्तौ भवन्तः, भवती भवत्यौ भवत्यः। सप्तम पाठः, पाठस्य नाम प्रश्नोत्तराणि, पाठ्यबिन्दुः प्रश्नवाचकाः। सुन्दरं, बहु उत्तमम्। अष्टम पाठः, सप्तम पाठः, अष्टम पाठः, कृतिका महोदय शृणोतु। सप्तम पाठः, सप्तमः पाठः, अष्टमः पाठः, पर्याप्तम्। अस्तु, भारती जाधव, भारती महोदया पठति वा? सप्तमः पाठः, पाठस्य नाम प्रश्नोत्तराणि, पाठ्यबिन्दु प्रश्नवाचकाः। अष्टमः पाठः, पाठस्य नाम मम दिनचर्या, पाठ्यबिन्दु समयः घटिकायन्त्रेण। घटिकायन्त्रेण। नवमः पाठः, पाठस्य नाम विवेकयुक्तमीनः, पाठ्यबिन्दुः
अस् धातु वर्तमानकालः। दशमः पाठः। पाठस्य नाम वयं भारतीयाः। पाठ्यबिन्दु अस् धातु वर्तमानकाले त्रिषु पुरुषेषु। एकादशः पाठः। पाठस्य नाम विद्यालयः। पाठ्यबिन्दु द्वितीया। द्वादशः पाठः। पाठस्य नाम गीतानि शृणोमि। पाठ्यबिन्दु शृणोति, ददाति, करोति। त्रयोदशः पाठः। पाठस्य नाम वस्त्राणि क्रीणामि। पाठ्यबिन्दु क्रीणाति, जानाति। चतुर्दशः पाठः। पाठस्य नाम उपदेशः। पाठ्यबिन्दु लोट् मध्यम पुरुषे। पंचदशः पाठः। पाठस्य नाम वीरांगना लक्ष्मीबाई। पाठ्यबिन्दु लट् लकारः भूतकालः। षोडशः पाठः। पाठस्य नाम ग्रीष्मावकाशः। पाठ्यबिन्दु अट् लकारः भूतकालः। सप्तदशः पाठः। पाठस्य नाम कोणार्कः। पाठ्यबिन्दु कत् वर्तु प्रत्ययः। अष्टादशः पाठः। पाठस्य नाम राणा प्रतापः। पाठ्यबिन्दु भविष्यकालः। सुंदरम, बहु उत्तमम्। लोट् लकारः, लोट् मध्यम पुरुषे। अग्रे अस्ति पंचदशः पाठः। लङ् लकार, लङ् लकारः। षोडशः लङ् लकारः। सप्तदशः पाठः। तवतु प्रत्यय। ये हमने पढ़ा नहीं है, इसलिए चिंता नास्ति, दोषः भवति। हाँ, अग्रे अस्ति अहं वदामि वा? मास्तु, अधुना पर्याप्तम्। अत्र पश्यन्तु, केवलम 18 पाठानां नामानि सन्ति। ये 18 पाठ के हमने नाम पढ़े हैं। ये आपसे क्यों पढ़वाए हैं? केवल पाठस्य नाम, पाठस्य क्रमांकः, पाठस्य नाम तथा पाठ्यबिन्दु, एतावत् पठन मात्रेण, इतना आप 2 मिनट में पढ़ सकते हैं, 3 मिनट में पढ़ सकते हैं। इतना पढ़ने मात्र से उस पाठ का नाम आपके सामने आ गया, पाठ्यबिन्दु आ गया, उस पाठ का पूरा चित्र आपके सामने आ जाएगा। मथुरा यात्रा, भवान भवन्तौ भवन्तः, भवती भवत्यो भवत्यः, इतना सुनते ही उस पूरे पाठ का चित्र जो आपने पढ़ा है आपके सामने आ जाएगा। यदि पाठ को हमने बोल करके पढ़ा है, ध्यान से पढ़ा है, एवमेव अग्रे अपि वयं पश्यन्तु, विवेकयुक्तः मीनः। कल के वर्ग में ही हमने पढ़ा था, विवेकयुक्तः मीनः, नवमः पाठः। पाठस्य नाम आगच्छति अस् धातुः वर्तमानकालः। इतना आते ही एकः जलाशयः अस्ति, अत्र त्रयः मीनाः सन्ति। एवं प्रकारेण सम्पूर्णं चित्रं, तत्र धीवराः आगच्छन्ति, ते वदन्ति, अत्र अनेके मीनाः सन्ति, वयं श्वः आगत्य तान् नेष्यामः। केवलं पाठस्य नाम तथा पाठ्यबिन्दु पठनेन, अपि च तेन सह पाठक्रमाङ्क पठनेन एतत् सर्वं स्मरणं भवति और एतस्य सहायता भवति अग्रे पाठस्य पठनेन। हाँ, अनिता महोदय, प्रथमं पाठं पठतु अधुना। अब पढ़िए पृष्ठ संख्या प्रथमः पाठ जो आप पढ़ रहे थे। स्वागतम्। अनम्यूट करोतु, म्यूट अस्ति, अनम्यूट करोतु। पाठस्य क्रमाङ्क प्रथम पाठ। पाठस्य नाम मम गृहं। पाठ्यबिन्दु एषः, एषा, एतत्। पृष्ठ संख्या 1। मम नाम गोविन्दः। एतत् मम गृहम्। एषः मम तातः। एषा अम्बा। एषः महानसः। एतौ घटौ। एते चषकाः। एषा स्थालिका। एते अग्निपेटिके। एताः छुरिका। एतत् छुरिकाः। एतत् उद्यानम्। एते फले। एतानि पुष्पाणि। एषा लता। एते मल्लिकालते। एताः कुल्याः। एषः कः? पर्याप्तं, बहु उत्तमं, सुन्दरम्। अग्रे गीता सोलंकी, गीता महोदय भवती पठतु अग्रे।
आमाचार्य पठतु। एषः कः एषः हारः एतौ कौ एतौ हस्तौ एते के एते नखाः एषा का एषा सञ्चिका एते के एते पत्रिके एताः काः एताः शाटिकाः एतत् किम् एतत् मुखम् एते के एते नेत्रे एतानि कानि एतानि कंकणानि। सुंदरम, बहुत उत्तम। एषा का, जब इसको पढ़ते हैं तो थोड़ा प्रश्न शैली में, एषा का एषा सञ्चिका। उत्तमः अभ्यासः। अस्तु, अग्रिमं पाठं मिनल मुन्दडा। द्वितीयः पाठ मिनल महोदय, मिनल मुन्दडा। आमाचार्य जी। द्वितीय पाठ उत्तम पाठस्य बाकी सब भी पढ़ रहे हैं ना अपने स्थान पर, आप में से किसी का भी नाम लेता हूं मैं। हाँ, पाठ्यबिंदु वर्तमान काले प्रथम पुरुष ति तः अन्ति पृष्ठ संख्या चतुर्थ। एषः राजेशः। राजेश उत्तमः छात्र। एष प्रतिदिन प्रातः शीघ्रम् उत्तिष्ठति, स्नानं करोति, देव नमति, पाठ पठति, देवं नमति, देवं नमति, पाठं पठति, अल्पाहार स्वीकरोति, अल्पाहारं स्वीकरोति, विद्यालयं गच्छति। राजेशस्य मित्र राकेशः। मित्रं राकेशः। राजेशस्य मित्रं राकेशः। एतो सह पठतः। विद्यालये अनेके शिक्षकाः सन्ति, ते सम्यक् पाठयन्ति, नीतिम् उपदिशन्ति, छात्राः श्रद्धया पठन्ति, स्वप्नकाल क्रीडन्ति। स्वल्पकाल क्रीडन्ति। राजेशः सायं गृहम् आगच्छति, गृहपाठं लिखति, भोजनं करोति, दूरदर्शनं पश्यति, तत पश्चात् शयनं करोति। सुंदरम, उत्तमः प्रश्नः, अभिनन्दनं। मयूरी महोदय। धन्यवाद आचार्य। तृतीयः पाठः। सर्वे सिद्धाः भवन्तु। कस्यापि नाम स्वीकरोमि, पृष्ठसङ्ख्या अग्रिमपाठस्य दृष्ट्वा स्थापयन्तु। पठतु। तृतीयः पाठ। अत्र आनन्दः पृच्छति, यदि प्रश्नः अस्ति तर्हि आनन्दः पृच्छति, उत्तरमस्ति तर्हि राजीवः वदति, बहुवचनमस्ति तर्हि वदन्ति। आमाचार्य। तृतीयः पाठः वयं मिलामः। पाठ्यबिन्दु अहम् आवां वयं, त्वं युवां यूयम्। परिचयः आनन्दः वदति, तव नाम किं? राजीवः आनन्दः पृच्छति, तव नाम किं? राजीवः वदति, मम नाम राजीवः। तव नाम? आनन्दः वदति, मम नाम आनन्दः। राजीवः पृच्छति, त्वं कुत्र गच्छसि? आनन्दः वदति, अहम् आपणं गच्छामि, एषः मम अनुजः सन्तोषः। राजीवः पृच्छति, युवां पठतः किम्? आनन्दः वदति, आम्, आवां पठावः। त्वं कुत्र गच्छसि? राजीवः वदति, अहमपि आपणमेव गच्छामि। आनन्दः वदति, सर्वे मिलित्वा गच्छामः। आपणिकः, यूयं किम् इच्छथ? सर्वे वदन्ति, वयं पुस्तकानि इच्छामः। आपणिकः वदति, एतानि पुस्तकानि पश्यत। सुन्दरं, बहु उत्तमम्, उत्तमः प्रयत्नः। धन्यवादः। चतुर्थः पाठः जायि पंडित, जायि महोदय। केवलं पाठं पठितुम् अवसरं ददामि,
गृहकार्यं भवन्तः लिखितवन्तः सन्ति, पाठं पठन्ति तर्हि पूर्वं पठितं सर्वं स्मरणं भवति। सर एक्सक्यूज मी सर, जी वो अनीता को वीडियो बंद करने को बोलो ना प्लीज। हाँ अभी किया है। हाँ अनिता महोदय वीडियो बंद करो तो तत् बार बार नोटिफाई हो रहा है यहाँ पे। वदामि? हाँ वदतु। आमां। पृष्ठसङ्ख्या 9 पाठ्यसङ्ख्या 4 पाठः। पाठस्य नाम सज्जनौ रामसोमौ। पाठ्यबिन्दुः एतौ तौ। एषः रामः, एतस्य सहोदरः सोमः। एतौ सर्वदा सहैव भवतः। प्रतिदिनं प्रातः सहैव विद्यालयं गच्छतः। तत्र पाठं सहैव पठतः। सायं सहैव विद्यालयतः प्रत्यागच्छतः। एकदा तौ मार्गे एकं धनस्यूतं प्राप्नुतः। तम् आरक्षकालयं नयतः। तयोः व्यवहारेण आरक्षकाधिकारी सन्तुष्टः। एतौ सज्जनौ स्तः परधनं न इच्छतः। अतः एतयोः कृते पारितोषिकं ददामि इति वदति। किन्तु तौ पारितोषिकं मास्तु इति वदतः गृहं प्रत्यागच्छतः। जननी जनकः च तयोः प्रशंसां कुरुतः। सुन्दरं, बहु उत्तमम्, अभिनन्दनानि। यदा पाठं पठामः तर्हि ह्रस्व दीर्घ अनुस्वार एतस्यापि अवधानं कुर्वन्तु। अद्य परीक्षणम् अस्ति सर्वेषां। यदि कुत्रचित् दोषः भवति भयं मास्तु, निराशा मास्तु। गृहं गत्वा पुनः अभ्यासं कुर्वन्तु। उत्तमं पठितुम् आप लोग कर सकते हैं, लेकिन क्या सुधार करना है वो पता चले, इसके लिए ये अभ्यास है। पंचमं पाठं केतन महोदय पठति वा? आम् आचार्य। हाँ स्वागतम्। पंचमः पाठः। सर्वे सिद्धा भवन्तु। कस्य कः क्रमाङ्कः आगच्छति इति अहं निश्चयं करोमि, भवन्तः सिद्धाः भवन्तु। और जब केतन महोदयः पठति अथवा अत्र अन्यः कोऽपि पठति, आपको भी चुप नहीं बैठना है, आपको भी ये पाठ पढ़ना है। क्या पता अगला नंबर आपका हो। केवल माइक म्यूट रखना है आपको, बाकी केतन महोदय से माइक अनम्यूट अस्ति। स्वागतम्। पंचमः पाठः पृष्ठसङ्ख्या 11। पाठस्य नाम वर्षाकालः। पाठ्यबिन्दु बहुवचनम्। वर्षाकाले गगने मेघाः भवन्ति। ते गर्जन्ति। सौदामिन्यः स्फुरन्ति। सर्वत्र जलं भवति। ग्रामे मार्गाः पङ्कमया भवन्ति। वर्षाकाले मण्डूकाः रटन्ति। मयूराः नृत्यन्ति। वृक्षाः पल्लविताः भवन्ति। बीजानि अंकुरितानि भवन्ति। क्षेत्राणि जलपूर्णानि समृद्धानि च भवन्ति। सस्य समृद्धानि च भवन्ति। कृषकाः कृषिं कुर्वन्ति। ते क्षेत्रेषु बीजानि वपन्ति। सस्यानि वर्धयन्ति। ते प्रसन्नाः भवन्ति। वर्षाकाले जलाशयाः पूर्णाः भवन्ति। कूपाः अपि पूर्णाः भवन्ति। नद्यः जलेन परिपूर्णाः भवन्ति। वर्षाकाले जनाः छत्रं धृत्वा गच्छन्ति। बालकाः नौकाः निर्माय कुल्यासु प्लावयन्ति। वृष्टिकारणतः देशस्य धान्यसमृद्धिः अधिका भवति। वृष्टिः देशस्य जीवननाडी अस्ति।
सुन्दरं बहु उत्तमम् उत्तमः प्रयत्नः मिलिशाः मिलि महोदय षष्ठः पाठः मयूरी महोदय अनुमतिः अस्ति गन्तुं मीटिंग अस्ति अतः एव पूर्वम् अवसरं दत्तवान् मिलि महोदय जी आचार्य स्वागतम् षष्ठः पाठः पाठस्य नाम मथुरा यात्रा पाठ्यबिन्दु भवान् भवन्तौ भवन्तः भवती भवत्यो भवत्यः पृष्ठ संख्या 13 भगवान् श्रीकृष्णः गोकुले आसीत् तदा अक्रूरः तत्र आगच्छति सः वदति हे कृष्ण भवान् मथुराम् आगच्छतु मातुलः कंसः आयुधपूजार्थम् आह्वयति इति अक्रूरः वदति भवन्तौ सज्जो भवताम् अहं रथम् आनयामि सः रथम् आनयति तदा गोपिकाः तत्र आगच्छन्ति ताः कृष्णं वदन्ति कृष्ण भवान् मथुरां मा गच्छतु अत्र एव तिष्ठतु अन्यथा अस्मान् अपि मथुरां नयतु कृष्णः वदति भवत्यः अत्र एव भवन्तु स्वकार्याणि कुर्वन्तु सः राधां वदति भवती चिन्तां मा करोतु अहं शीघ्रं प्रत्यागच्छामि गोपाः अपि तत्र आगच्छन्ति तदा बलरामः तान् वदति भवन्तः निश्चिन्ताः भवन्तु स्वकर्तव्यानि निर्वहन्तु आवां शीघ्रं प्रत्यागच्छावः इति यशोदां रोहिणीं च नमस्कृत्य तो वदतः भवत्यो दुःखं मा कुरुताम् आवां सुखेन प्रत्यागच्छावः ततः सर्वान् नमस्कृत्य तो रथेन मथुरां गच्छतः सुन्दरं बहु उत्तमम् अभिनन्दनानि अग्रे पूर्वा महोदय पठति वा सप्तमं पाठं पूर्वा सरदेसाई सोनल दीक्षित सोनल महोदय पठतु प्रश्नः अस्ति पृच्छति उत्तरमस्ति वदति आम् आचार्य सप्तमः पाठः पाठस्य नाम प्रश्नोत्तराणि पाठ्यबिन्दुः प्रश्नवाचकाः शीला पृच्छति लते त्वं किं करोषि लता वदति अहं पाठं पठामि त्वं शीला वदति अहम् अन्यत्र गच्छामि लता पृच्छति कुत्र गच्छसि शीला वदति विपणिं गच्छामि लता पृच्छति कदा शीला वदति इदानीम् एव लता पृच्छति किमर्थं शीला वदति वस्तूनि आवश्यकानि अतः गच्छामि लता पृच्छति वस्तूनि कुतः आनयसि शीला वदति विपणिमध्ये केशवलाल आपणतः आनयामि लता वदति मम अपि वस्तूनि आवश्यकानि अहमपि आपणम् आगच्छामि कञ्चित् कालम् अत्र उपविशतु पश्चात् गच्छावः शीला वदति तथैव भवतु सुन्दरं बहु उत्तमम् अभिनन्दनं मंजुला ठक्कर मंजुला महोदय आम् आचार्य अष्टमः पाठः आम् पृष्ठसङ्ख्या 18 पाठसङ्ख्या अष्टमः पाठः पाठस्य नाम मम दिनचर्या समयः घटिकायन्त्रेण
मम नाम दिनेशः। अहं प्रातः काले 5 वादने उत्तिष्ठामि। अनन्तरं दन्तधावनं करोमि। मुखप्रक्षालनं करोमि। प्रातः स्मरणं करोमि। 6 वादने सूर्यनमस्कारं करोमि। 7 वादने स्नानं करोमि। अनन्तरं पाठं पठामि। गृहकार्यं करोमि। 8 वादने अल्पाहारं स्वीकरोमि। 9 वादने विद्यालयं गच्छामि। तत्र पाठान् पठामि। मध्याह्ने 12:30 भोजनं करोमि। सायङ्काले 4:30 क्रीडाङ्गणे क्रीडामि। 6:15 आगच्छामि। रात्रौ 7:15 भोजनं करोमि। अनन्तरं पादोनदशवादनपर्यन्तं पाठान् पठामि। 10 वादने शयनं करोमि। रमेश, त्वं कदा उत्तिष्ठसि? अहं 5:30 उत्तिष्ठामि। शारदा कदा अल्पाहारं स्वीकरोति? शारदा 8:15 अल्पाहारं स्वीकरोति। बालाः कदा विद्यालयं गच्छन्ति? बालाः 9:15 विद्यालयं गच्छन्ति। सायङ्काले 4:15 विद्यालयस्य घण्टा नदति। वयं 6:15 गृहं गच्छामः। सुन्दरं, बहु उत्तमं। किञ्चित् कालं तिष्ठतु नेहा महोदय, एतं पाठं पठित्वा गच्छतु। अग्रिमः पाठः अस्ति 9मः पाठः, क्षम्यताम्। नेहा छाया। जी, नवमः पाठः। पाठस्य नाम विवेकयुक्तः मीनः। पाठ्यबिन्दुः असधातु वर्तमानकालः। एकः जलाशयः अस्ति। अत्र 3 मीनाः सन्ति। ते सुखेन जीवन्ति। एकदा धीवराः तत्र आगच्छन्ति। ते वदन्ति, अत्र अनेके मीनाः सन्ति। वयं श्वः आगत्य तान् वेश्यामः। अनन्तरं ततः गच्छन्ति। एकः मीनः वदति, अहं भीतः अस्मि। युवां कथं भीतौ न स्तः? अन्यौ वदतः, आवां धीरौ स्वः, अतः नास्ति चिन्ता। प्रथमः वदति, वयम् अन्यत्र गच्छामः। द्वितीयः वदति, त्वं वृथा भीतः असि। वयं बहुकालतः अत्र सुखेन स्मः। किमर्थम् अन्यत्र गच्छामः इति। प्रथमः वदति, अहं भीतः अस्मि, अहम् अन्यत्र गच्छामि इति। तृतीयः वदति, त्वम् एकः गच्छ, आवाम् अत्र एव स्वः। प्रथमः मीनः अन्यं जलाशयम् अगच्छत्। अनन्तरदिने धीवराः तत्र आगच्छन्ति। जलाशयं पश्यन्ति। तत्र मीनौ स्तः। धीवराः तौ गृहीत्वा नयन्ति। सुन्दरं, बहु उत्तमम्, अभिनन्दनानि। अग्रिमः पाठः जागृति महोदय, 10मः पाठः। पाठ्यबिन्दुः 23। 10मः पाठः। पाठस्य नाम वयम भारतीयाः। पाठ्यबिन्दुः असधातुः वर्तमानकाले त्रिषु पुरुषेषु। एषः भारतदेशः अस्ति। एषः प्राचीनः ऐतिहासिकः सांस्कृतिकदेशः अस्ति। अत्र अनेकाः भाषाः, विविधानि मतानि च सन्ति। बहुविधाः
आचाराः विचाराः च सन्ति तथापि वयं भारतीयाः संस्कृतसूत्रबद्धाः स्मः वयं भारतीयाः इति भावना अत्र सुदृढा अस्ति भवान् हिन्दुः अस्ति सः मुस्लिमः अस्ति त्वं क्रैस्तः असि अहं सिक्खः अस्मि इति एषा भावना अत्र भेदिका न अस्ति वयं सर्वे भारतीयाः स्मः भारतीयाः वयं धन्याः सुन्दरं बहु उत्तमम् अभिनन्दनानि धन्यवादः। पाठं कथं पठामः इति भवन्तः अभ्यासं कुर्वन्ति वाचनस्य अभ्यासः अस्ति 11 पाठः सञ्जय महोदयः पठति वा आम् आचार्य स्वागतम् एकादशः पाठः पाठस्य नाम विद्यालयः पाठ्यबिन्दुः द्वितीया एषः अस्माकं विद्यालयः विशालः अस्ति अत्र 500 छात्राः पठन्ति विद्यालयस्य भवनं सुन्दरम् विद्यालयः पर्वतस्य उपरि अस्ति विद्यालयस्य वामतः उद्यानम् अस्ति दक्षिणतः अपि उद्यानम् अस्ति विद्यालयस्य पुरतः ध्वजस्तम्भः अस्ति विद्यालयस्य पृष्ठतः वृक्षाः सन्ति एषा अस्माकम् अध्यापिका रमा एषा अस्मान् संस्कृतं पाठयति सा कथां श्रावयति पाठ्योपकरणानि दर्शयति सुभाषितानि वाचयति गीतानि अपि गायति सम्भाषणम् अपि बोधयति अस्माकं गणिताध्यापकः उत्तमतया गणितं बोधयति सः उत्तरकथनार्थम् अस्मान् प्रेरयति विनोदकणिकाः उक्त्वा सर्वान् हासयति सुन्दरं बहु पर्याप्तं बहु सुन्दरं नेहल महोदय पठति वा अग्रे पाठम इसी पाठ को पूरा करेंगे आचार्य कैन आई लीव आम् अनुमतिः अस्ति कोकिला महोदय पूर्णं करोतु अग्रे कहाँ तक 11 पाठ तृतीयः परिच्छेदः वयं विद्यालयारम्भसमये प्रार्थनाश्लोकान् वदामः ततः प्रमुखवार्ताः शृणुमः अनन्तरं स्वकक्षां गच्छामः सायं 5 वादनपर्यन्तं वयं पाठान् पठामः मध्याह्ने भोजनविरामसमये पाथेयं स्वीकुर्मः सायं वयं क्रीडामः क्रीडा आनन्दं ददाति शक्तिम् अपि ददाति अनुशासनं बोधयति परस्परमैत्रीं वर्धयति गृहे वयं पाठान् पठामः प्रश्नानाम् उत्तराणि लिखामः श्लोकान् कण्ठस्थीकुर्मः ततः स्वज्ञानं वर्धयामः वयम् उत्तमाः छात्राः भविष्यामः सुन्दरं बहु उत्तमम् अभिनन्दनानि 12 पाठः पूजा महोदय पठति पठतु 12 पाठः पाठ्यबिन्दु नोति नाति ति गीतानि शृणोमि माता पृच्छति वत्स किं करोषि पुत्रः वदति गीतानि शृणोमि माता पृच्छति प्रातः कालतः गीतानि
शृणोषि तदपि सर्वाणि कार्याणि विहाय। पुत्रः पृच्छति किं भवत्यः न शृण्वन्ति? माता वदति वयम् अपि शृणुमः किन्तु कदाचित् एव, न तु आदिनम्। पुत्रः वदति एतत् श्रवणमन्त्रं मित्रत्वम्, सायं प्रतिददातु इति उक्तवान् अस्ति इति उक्तवान् अस्ति सः। उक्ते समये न प्रतिददामि चेत् अग्रे न ददामि, यतः सः प्रतिदिनं तां शृणोति। माता वदति आम्, सर्वे स्वयन्त्रम् अन्यस्मै न ददति, न दद्मः इति वदन्ति ते। पुत्रः वदति एषः न तादृशः, एतानि गीतानि उत्तमानि सन्ति, शृणोतु। स्वकीयं यन्त्रं ददामि, नयतु इति पुनः पुनः वदति। सन्तोषेण यन्त्रं ददाति अपि। अम्ब मह्यम् अपि श्रवणयन्त्रं दापयतु तदा। माता वदति किं करवामः वत्स, अस्माकं गृहस्य आर्थिकस्थितिः सर्वदा सामान्या एव। भवतः जनकः यावत् धनसम्पादनं करोति तावत् अपर्याप्तं भवति। असहायः सः किं वा करोतु? पुत्रः वदति अम्ब अद्यत्वे बहवः बालाः अपि उद्योगं कुर्वन्ति किल, अहम् अपि उद्योगं करोमि। माता वदति मास्तु वत्स, भवान् धनसम्पादनचिन्तां मा करोतु, तत् वयं कुर्मः। भवान् पठने गतिं करोतु। अलं वार्तालापेन शीघ्रं गीतानि शृणोतु, अनन्तरं श्रवणयन्त्रं मित्राय प्रतिददातु। सुन्दरं, बहु उत्तमम्, अभिनन्दनम्। उत्तमः अभ्यासः। अन्तिमः एकः पाठः अस्ति। वयं 13 पाठपर्यन्तं पठितवन्तः सर्वं। अन्तिमं पाठम् अमित महोदयः पठति वा? स्क्रीन् दृष्ट्वा अमित कुमार महोदय पठति वा? रमेश पूर्वं 13 पाठ पाठिबिन्दु वस्त्राणि क्रीणामि। पाठस्य नाम वस्त्राणि क्रीणामि, पाठिबिन्दु क्रीणाति जानाति। रमेश नालिनी भगिनी अत्र समीपे आपणाः कुत्र सन्ति? नालिनी किं क्रेतुम् इच्छति भवान्? वस्त्राणि, प्रसाधन सामग्री उत अन्यत् किमपि? रमेश अहं वस्त्राणि क्रीणामि, अन्य वस्तूनि पश्यामि, मूल्यं दृष्ट्वा क्रीणामि। नालिनी चाहे भवान् करोर्बाग आपणं गच्छतु, तत्र वस्त्रापणाः बहवः, तत्र वस्त्राणि क्रीणातु, वयमपि तत्रैव वस्त्राणि क्रीणीमः। रमेश अस्तु। रमेश अहम् अस्य आपणस्य विषये अधिकं न जानामि। पर्याप्तं, बहु समीचीनम्। अहम् अस्य आपणस्य विषये अधिकं न जानामि। सुन्दरं, बहु उत्तमं, पर्याप्तं। अनघा महोदय पूर्णं करोतु अग्रे।
अहं बोधयामि ध्वनिः नास्ति आम् आचार्य माइक किया है आचार्य आम् आचार्य अहं बोधयामि भवान् वस्त्राणि मार्गपार्श्वे मा क्रीणातु ते वञ्चयन्ति आपणे एव क्रीणातु रमेशः बहवः मार्गपार्श्वे क्रीडन्ति इह नलिनी तथापि भवान् तत्र मा गच्छति रमेशः अस्तु अत्र सङ्गणकीयवस्तूनाम् आपणः कुत्र अस्ति इति किं भवती जानाति नलिनी न स्मरामि मम अग्रजः जानाति अनुजादयः अपि जानन्ति अहं कञ्चित् वदिष्यामि स्यात् नेहरू प्लेस् इति स्थाने सुंदरम, बहु उत्तमम, अभिनंदन। सर्वे पाठम पठित, सबको अवसर दिया, उसके बावजूद हमने इस आधे घंटे में 13 पाठ किए। सबको अवसर दिया बोलने में, साइड करने में, और आप अकेले बैठ के स्वयं यदि आवृत्ति करेंगे तो और जल्दी से आप कर सकते हैं। किंतु एवं एकवारं द्विवारं त्रिवारं यदि आवृत्ति ही भवति तर्हि संपूर्णः पाठः सम्यक् स्मरणे भवति, पाठस्य शब्दानाम् अवगमनं भवति, पाठस्य विषयस्य अपि वयं वाक्ये अथवा व्यवहारे प्रयोगं कर्तुं समर्थाः भवामः। अतः एवं प्रकारेण मध्ये मध्ये एकवारं द्विवारम् आवृत्तिं कुर्वन्तु इति आग्रहः। अस्तु, अधुना विलम्बः पर्याप्तः अभवत्, वयम् अत्रैव वर्गं स्थगयामः, सम्पन्नं कुर्मः। सर्वेषाम् अपि विलम्बः भवति, अधिकं समयं न स्वीकरोमि, किन्तु एकवारं प्रात्यक्षिकम् आवश्यकम् आसीत्। अतः एवं प्रकारेण भवन्तः सर्वे कुर्वन्तु। कदाचित् नेटवर्क समस्या कारणेन अथवा अन्य कारणेन अत्र यदि अभ्यासः न भवति सम्यक्, स्वयम् अपि उपविश्य अभ्यासं कुर्वन्तु। अधुना शान्तिमन्त्रं वदामः, वर्गं सम्पन्नं कुर्मः। सम्यक् उपविशामः, नेत्रद्वयं निमीलयन्तु। प्रथमं श्लोकार्धम् अर्धपङ्क्तिम् अहं वदामि, अनन्तरं मिलित्वा। ॐ सर्वे भवन्तु सुखिनः, ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमो नमः नमो नमः आचार्य। नमो नमः आचार्य जी। नमो नमः आचार्य। अवसरः अद्य न आगच्छति, ते प्रयत्नं कुर्वन्तु, आगामि वारे तेषामपि अवसरः भविष्यति। स्वागतम्। कुल्याः इत्युक्ते झरने, नाली। धन्यवाद। बारिश में जो झरने बहने लगते हैं, कुल्या, कुल्ये, कुल्याः, बहुवचनम। सम्यक्, स्वागतम्। धन्यवादाः। पुनर्मिलामः। पुनर्मिलामः। नमो नमः। नमो नमो नमः नमः आचार्य। पुनर्मिलामः। पुनर्मिलामः। नमो नमः। नमो नमः आचार्य महोदय। नमो नमः। पुनर्मिलामः। सर कौन सी क्लास को बेस्ट बोलने का ये समझ में नहीं आता मुझे। एवरी क्लास इज बेस्ट। जिसमें आप सब होते हैं वही क्लास बेस्ट है। आप सब अच्छे से उत्साह से प्रयत्न करते हैं, सभी क्लास अच्छी हो रही और सभी छात्र अच्छे से आराम से अपने स्थान पर बैठते हुए ही अच्छे से अभ्यास कर रहे हैं। घर में रह करके पढ़ने का मन कम होता है, लेकिन सब पढ़ रहे हैं, तो सभी क्लास बेस्ट है। और धन्यवाद आचार्य। आप सब और पूरी क्लास को आपने एंजॉय किया, अभिनंदन, धन्यवाद। नमो नमः।
नमो नमः। धन्यवाद आचार्य, नमो नमः। नमो नमः, स्वागतं गीता महोदये। अस्तु, पुनर्मिलामः।